चरमन्दवन्द्याय मङ्गलम् वरचरणे त्रिबोधाय मङ्गलम् गुरुरोपहाराय गुरुरादिराजाय गुरुरोपहाराय गुरुरादिराजाय परिपूतदेहाय मङ्गलम् शिव विश्वैकपालाय मङ्गलम् भवमूलभङ्गाय मङ्गलम् शिव शिवलिङ्गसङ्गाय मङ्गलम् भवमङ्गलाङ्गाय शिवपिङ्गजूडाय भवमङ्गलाङ्गाय शिवपिङ्गजूडाय कवितुङ्गसेव्याय मङ्गलम् शिव विश्वैकपालाय मङ्गलम् काशीपुरेशाय मङ्गलम् कविकाशीनाथेशाय मङ्गलम् क्लेशापहाराय भाषाप्रमोदाय क्लेशापहाराय भाषाप्रमोदाय श्रेषाभिमान्याय मङ्गलम् शिव विश्वैकपालाय मङ्गलम् श्रीविश्वाराध्याय मङ्गलम् शिव विश्वैकपालाय मङ्गलम् शिव विश्वैकपालाय मङ्गलम् ॐ वागर्थायव सम्पृक्तो वागर्था प्रतिपत्तये जगतपितरौ पार्वतीपरमेश्वरः सम्मदेव पार्वतीपरमेश्वर महादेव। श्रीमद् जगद्गुरु पंचाचार्य महाराज की जय।